इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीतत्रिपाठी। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्रमोदिना जेन्जी अथ जेन् अल्फा इत्येतेषां किशोरवयबालानां देशः विकसितराष्ट्रस्य लक्ष्यम् अन्विष्यतीति उक्तम्। राष्ट्रपतिः द्रौपदी मुर्मुः वीरबालदिवसस्यावसरे प्रधानमन्त्री राष्ट्रियबालपुरस्कारः अयच्छत्। एते पुरस्काराः प्रापकान् प्रोत्साहयिष्यन्ति, समग्रस्य देशस्य बालान् अपि प्रेरयिष्यन्तीति उक्तवती च। विदेशमन्त्रालयः अकथयत् यत् H-1B वीजा प्रतिबन्धनेन उत्पन्नानि विघ्नानि परिहर्तुं भारतम् अमेरिकादेशेन सह सक्रियतया संलग्नमस्ति इति। कृषि कृषक कल्याण मंत्री शिवराज सिंह चौहानेन विकसित भारत जी रामजी योजनान्तर्गतं सुनिश्चितं वृत्ति नियोजनं सपादशतदिनानि यावत् वर्धितम् इति दृढीकृतम्। अपि च महिला क्रिकेट क्रीडायां भारत श्रीलंका देशयोः मध्ये तृतीया 20-20 अन्ताराष्ट्रिय क्रीडा अद्य सायंकाले तिरुवनन्तपुरं नगरे भविष्यति। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्रमोदिना उक्तं यत् यूनः राष्ट्रनिर्माणाय केन्द्रे स्थापयित्वा नूतनाः नीतयः निर्मीयन्ते इति। अद्य नवदिल्ल्याः भारतमण्डपम् इत्यत्र वीरबालदिवस कार्यक्रमम् अभिसम्बोधयन् श्रीमोदी अवदत् यत् जेन्जी तथा जेन् अल्फा इत्येतौ देशं विकसितराष्ट्रं निर्मातुं लक्ष्यम् अन्विष्यन्ति। सः अवधानं दत्तवान् यत् अन्तरिक्षं, क्रीडा, विनिर्माण इत्यादिषु विविधक्षेत्रेषु सर्वकारेण स्वीकृतानां प्रत्येकम् उपक्रमाणां केन्द्रे युवानः एव तिष्ठन्ति। श्रीमोदी अवदत् यत् तेषां प्रतिभायाः, आत्मविश्वासस्य, नेतृत्वस्य च उपयोगाय उत्तमान् अवसरान् प्रदातुं सर्वकारः प्रतिबद्धः अस्ति इति। साहेबजादा बाबा जोरावर सिंहस्य, बाबा फतेह सिंहस्य च अनुकरणीयस्य साहसस्य, त्यागस्य च स्मरणम् अद्य देशे भवति। श्रीमोदी अवदत् यत् विगत 4 वर्षेषु वीरबाल दिवसस्य माध्यमेन साहेबजादानां प्रेरणाः, बलिदानं च यूनः प्रति प्रसारितम्। बीते 4 वर्षों में वीर बाल दिवस की नई परंपरा ने साहिबजादों की प्रेरणाओं को नई पीढ़ी तक पहुंचाया है। वीर बाल दिवस ने साहसी और प्रतिभावान युवाओं के निर्माण के लिए एक मंच भी तैयार किया है। हर साल जो बच्चे अलग अलग क्षेत्रों में देश के लिए कुछ कर दिखाते हैं, उन्हें प्रधानमंत्री राष्ट्रीय बाल पुरस्कार से सम्मानित किया जाता है। प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् तस्य सर्वकारः जीवनस्य सुगमतां वर्धयितुं प्रतिबद्धः अस्ति। आगामिषु कालेषु च परिष्कारस्य मार्गः इतोपि उत्साहेन प्रवर्तते। सामाजिकान्तर्जालीये पटले माइगोव इंडिया इत्यत्र एकं लेखं विनिमयीकुर्वन् श्रीमोदिना उक्तं यत् 25-2000 कथं शासनक्षेत्रे स्पष्टपरिवर्तनस्य प्रतीकः अस्ति, यस्मिन् परिष्कारः परिणामेषु केन्द्रितः अस्ति, न तु जटिलतायाम्। सः अधोरेखितवान् यत् सरलकर विधिः, द्रुततर विवाद निवारणम्, आधुनिक श्रम संहिता, अपराध मुक्त अनुपालनेन नागरिकेभ्यः, व्यवसायेभ्यः च समाह्वानानि न्यूनीकृतानि। प्रधानमन्त्री अवदत् यत् तस्य सर्वकारस्य विश्वासः, पूर्वानुमेयता, दीर्घकालिकवृद्धिः च महत्वपूर्णा सन्ति इति। सम्यक् परिकल्पिता नीतयः निःशब्दतया दैनन्दिनजीवनं कथं परिष्कारयितुं शक्नुवन्ति इति दर्शयति। अद्य नवदिल्लीनगरे मुख्यसचिवानां 5मं राष्ट्रियसम्मेलनम् आरभत। प्रधानमन्त्रिणा नरेन्द्रमोदिना श्वः अस्य मासस्य 28 दिनाङ्के च सम्मेलनस्य अध्यक्षता करिष्यति। त्रिदिवसीयसम्मेलनस्य उद्देश्यं राष्ट्रियप्राथमिकतासु संरचितेन सुस्थिरेण च संवादेन केन्द्र-राज्य-सहभागित्वं सुदृढं कारणीयम् अस्ति। प्रधानमन्त्रिणः सहकारी संघवादस्य दृष्ट्या स्थापितम् अयं सम्मेलनं केन्द्रराज्ययोः सहयोगस्य मञ्चरूपेण कार्यं करोति।
अद्य नवदिल्ल्यां वीरबालदिवसावसरे राष्ट्रपतिपदासीना द्रौपदी मुर्मुः उत्कृष्ट योग्यतायुतेभ्यः बालेभ्यः बालाभ्यश्च प्रधानमन्त्री राष्ट्रिय बालपुरस्कारान् प्रदत्तवती। अस्मिन् वर्षे 18 राज्याणां केन्द्रशासितप्रदेशानां च 20 बालाः पुरस्कृताः सन्ति। अस्मिन् अवसरे राष्ट्रपतिः अवदत् यत् एते पुरस्काराः प्रापकान् प्रोत्साहयिष्यन्ति, अन्यान् बालान् अपि प्रेरयिष्यन्ति च। राष्ट्रपतिः मुर्मुः अवदत् यत् पुरस्कारविजेतारः बालाः शौर्यक्षेत्रे, कला संस्कृतिक्षेत्रे, पर्यावरणक्षेत्रे, नवान्वेषणक्षेत्रे, विज्ञानतन्त्रज्ञानक्षेत्रे च असाधारणं योगदानं दत्तवन्तः। आप जैसे वीर और प्रतिभाशाली बच्चे निरंतर अच्छा काम करते रहेंगे। ये तो शुरुआत है, जिंदगी बहुत उड़ान करने के लिए बाकी है। मुझे लगता है आपके प्रतिभा से भारत जरूर उत्साहित होगा और बहुत सारे बच्चे आपको फॉलो करेंगे। वो भी अपना अपना हुनर दिखाने के लिए वो भी प्रयास जरूर करेंगे। राष्ट्रपतिः अवदत् यत् अयं दिवसः प्रतिवर्षं साहबजादा बाबा जोरावर सिंह वर्यस्य, बाबा फतेह सिंह वर्यस्य च बलिदानानां स्मरणार्थम् आचर्यते। ययोः अतुल्यः त्यागः सर्वान् प्रेरयति। एतौ गुरुगोविन्द सिंह वर्यस्य पुत्रौ आस्ताम्। राष्ट्रपतिः इत्यपि अकथयत् यत् यदा देशस्य बालकाः देशभक्तीनाम् उच्च आदर्शैश्च प्रेरिताः भवन्ति तदा तस्य राष्ट्रस्य मानवता निश्चिता भवति। सिख पंथ के 10वें गुरु और सभी भारतवासियों के लिए पूजनीय गुरु गोविंद सिंह जी और उनके 4 बेटों ने सत्य और न्याय के पक्ष में युद्ध और संघर्ष करते हुए बलिदान दिए थे। आज के दिन हम उनके 2 सबसे छोटे साहिबजादों का स्मरण करते हैं। केवल 9 साल के बाबा जोरावर सिंह जी और उनसे भी छोटे 7 साल के बाबा फतेह सिंह जी ने निडरता और साहस का अद्भुत उदाहरण प्रस्तुत किया था। तस्याः भाषणे राष्ट्रपतिः केचन पुरस्कार विजेतॄणां बालकानाम् असाधारण उपलब्धिः उद्घाटितवती। आकाशवाण्याः कतिपयैः पुरस्कृतबालैः वार्तालापं कृतम्। कर्णाटकस्य 15-वर्षीया तरणवीरा धीनिधि देशिंगु उक्तवती यत् सा राष्ट्रपतिना बालपुरस्कारं प्राप्य सम्मानिता अनुभवति इति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। H-1B वीजा धारकाणां भारतीय नागरिकाणां पुरतः उत्पन्नान् विघ्नान् परिहर्तुं न्यूनीकर्तुं च भारतदेशः अमेरिकादेशेन सह सक्रियतया चर्चायै संलग्नः अस्ति। अद्य नवदिल्ल्यां वार्ताहरान् सम्बोधयन् विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयसवालः अवदत् यत् अमेरिकादेशस्य वीजा नियुक्त्यै समयनिर्धारणाय, पुनर्निर्धारणाय वा विलम्बं कष्टानि च सम्मुखीकृताः भारतीयनागरिकाः सर्वकाराय बहुवारम् अभ्यावेदनानि प्रदत्तवन्तः। सः अवदत् यत् भारतेन नवदिल्ल्यां, वाशिंग्टन डीसी नगरे च अमेरिकादेशस्य उच्चाधिकारिणां समक्षम् एताः चिन्ताः उत्थापिताः सन्ति इति। केन्द्रीय ग्रामीण विकास मंत्री शिवराज सिंह चौहानः अवदत् यत् विकसित भारत जीरामजी योजनान्तर्गतं स्वतन्त्रतायाः शताब्दवर्षपर्यन्तं विकसित भारतस्य संकल्पं साकारयितुं ग्रामेषु विकासकार्याणि सम्पाद्यन्ते। डीडी न्यूज इत्यनेन सह वार्तालापं कुर्वन् श्री चौहानः अवदत् यत् इयं योजना प्रति ग्रामीण परिवारस्य वैधानिक वृत्त्यावसर प्रत्याभूतिं 100 दिवसात् सपाद 100 दिनानि यावत् वर्धयिष्यति। मंत्री अवधानं दत्तवान् यत् नव अधिनियम इतः विकसित भारत जीरामजी अधिनियमानुसारं यदि आवेदनस्य 15 दिवसेषु कार्यस्य व्यवस्था न भवति तर्हि अनिवार्यतया निरुद्योगभत्ता इति देयराशि प्रदास्यते इति। श्री विकसित भारत के लिए विकसित गांव बनाने के लिए भी उपयोग करेंगे। To create a developed India and a developed village, we will use the scheme. Providing employment is number 1 and building a developed village is number 2. Thirdly, we have also made sure that undeveloped महिला क्रिकेट क्रीडायां भारत श्रीलंका देशयोः मध्ये तृतीया 20-20 अन्ताराष्ट्रिय क्रीडा अद्य तिरुवनन्तपुरं नगरे भविष्यति। क्रीडायाः प्रसारणं सायं 7 वादने भविष्यति इति वार्ताः।